इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। प्रशासनेन शिक्षया सह चिकित्साकेन्द्राणि यावत् सम्पर्कजालं वर्धनाय तमिलनाडु उत्तरप्रदेशयोः तिरुपति पाकला कटपाडी रेलमार्गस्य द्विगुणीकरणं स्वीकृतम्। भारतं फ्रांसदेशात् 26 राफेलाख्यानि सागरीययुद्धविमानानि क्रेष्यति। आरबीआई इत्यनेन रेपो इति प्रतिदेयमितौ 25 आधाराङ्काणां कर्तनपूर्वकं 6% कृतम्। विकासः प्रवर्धेत इति धिया औदार्यमार्गं चितमस्ति। प्रधानमन्त्रिणा नरेन्द्रमोदिना भारतस्य वर्धमानं वैश्विकविश्वासं प्रेरणास्रोतत्वेन तस्य भूमिकायां प्रकाशः पातितः। अपि च चीनदेशेन प्रत्युत्तरात्मकायां गतिविधौ अमेरिकादेशीये आयाते 84% टैरिफाख्यम् आयातशुल्कः योजितः। वाशिंगटनस्योपरि च बलाद्भयप्रयोगस्य आक्षेपः प्रख्यापितः। अथ वार्ताः विस्तरेण। आन्ध्रप्रदेशे तमिलनाडुराज्ययोः तिरुपति पाकला कटपाडी एकलरेलमार्गखण्डस्य द्विगुणनं सर्वकारेण अनुमोदितमस्ति। केन्द्रीयमन्त्रिमण्डलस्य उपवेशने कृतानां निर्णयानां विषये अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन् सूचनाप्रसारणमन्त्री अश्विनी वैष्णवः अवदत् यत् इयं परियोजना वेल्लोर तिरुपति नगरयोः शैक्षणिकचिकित्साकेन्द्रयोः मध्ये सम्पर्कं वर्धयिष्यति। तिरुपति से काटपाड़ी की डबलिंग 1332 करोड़ रुपीस का प्रोजेक्ट है ये। आप इस एरिया में देखेंगे बहुत सारा एग्रीकल्चर प्रोडक्ट है। फिर वेल्लूर और तिरुपति दोनों मेडिकल और एजुकेशन के बड़े हब बने। कंप्लीट रायलसीमा रीजन इस पूरे क्षेत्र में इस प्रोजेक्ट से बेनिफिट मिलेगा। 2 डिस्ट्रिक्ट्स आंध्रा की चित्तूर और तिरुपति और तमिलनाडु में वेल्लूर, इन 3 डिस्ट्रिक्ट्स को डायरेक्ट इस प्रोजेक्ट का बेनिफिट मिलेगा। जीरकपुर बाईपास मार्गम इत्यस्य षट्मार्गीय निर्माणम् अपि सर्वकारेण अनुमोदितम्। यस्य अनुमानितव्ययः 78 कोटि रूप्यकाणि वर्तते। श्री वैष्णवः अवदत् यत् पंजाब हरियाणा प्रदेशयोः विस्तृतं राजमार्गं 19.2 किलोमीटर मितं यावत् भविष्यति। भारतं फ्रांसदेशात् 26 संख्याकानि राफेल इति उतग्रविमानानि क्रेष्यति। एतत् क्रयणम् आगामि दिवसेषु औपचारिकरूपं यास्यति। रक्षासूत्रानुसारं 26 संख्याकेषु राफेल इति उतग्रविमानेषु 22 विमानानि एकासनयुतानि, 4 आसनद्वययुतानि भविष्यन्ति। एतानि विमानानि भारतीय नौसेनायाः आवश्यकतानुसारं सज्जितानि करिष्यन्ते। भारतीय रिजर्व बैंक इत्यनेन अद्य स्वकीय रेपो दर इत्यस्मिन् 25 आधाराङ्काणाम् अपचितिः कृता अस्ति। येन मूल्यमिदं प्रतिशत सपाद षडङ्कतः अपचीय 6% जातम्। 5 वर्षाणां विरामानन्तरं क्रमशः इयं द्वितीया अपचितिः वर्तते। अनेन विकासः तीव्रतां भजते, यतोहि अनेन ऋणस्य प्रतिदेयं न्यूनं भवति। जनाश्च ऋणग्रहणे समुत्सुकाः भविष्यन्तीति मन्यते। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य सबलं प्रोक्तं यत् भारते विश्वस्य गभीरः विश्वासः वर्धते। देशस्य प्रयत्नाः परिणामाः च प्रेरणास्रोतांसि भवन्ति। श्रीमोदी उल्लेखम् अकरोत् यत् वैश्विकसंस्थानानि अधुना भारतं प्रति पश्यन्ति सन्ति, यतोहि भारतस्य प्रगतिः अन्येषां मार्गं प्रशस्तं करोति। ध्यानास्पदं वर्तते यत् प्रधानमन्त्री अद्य नवदिल्ल्यां नवकार महामन्त्र दिवसस्य अवसरे आयोजिते कार्यक्रमे सम्बोधयन् आसीत्। सः एतत् वक्तव्यं जैनदर्शनेन सह संयोज्य परस्पर सहयोगेन जीवनं वर्धते इति अवधानं दत्तवान्। जैन धर्म हमें बाहरी दुनिया नहीं, खुद को जीतने की प्रेरणा देता है। जब हम खुद को जीतते हैं हम अरिहंत बनते हैं। और इसलिए नवकार महामंत्र मांग नहीं है, ये मार्ग है। एक ऐसा मार्ग जो इंसान को भीतर से शुद्ध करता है, जो इंसान को सौहार्द की राह दिखाता है। भारते निर्मितानाम् अधिकाधिकानां वस्तूनां क्रयणं करणीयम्, अपि च अन्याः अपि तादृशं कर्तुं प्रोत्साहिताः करणीयाः इति उक्त्वा प्रधानमन्त्री स्थानीय उत्पादान् प्रवर्धयितुम् अपि जनानाम् आह्वानं कृतवान्। सः स्थानीयात् वैश्विकं भवितुम् अस्य आवश्यकताम् अधोरेखितवान्।
साथियों, जब मैं वोकल फॉर लोकल कहता हूं, जो सामान बना है भारत में, जो बिके भारत में भी और दुनिया भर में, जिस सामान को बनाने में किसी भारतीय के पसीने की खुशबू हो, जिस सामान में भारत की मिट्टी की महक हो, हमें उसे खरीदना है और दूसरों को भी प्रेरित करना है। स्वकीय भाषणे प्रधानमन्त्री मोदी प्रोक्तवान् यत् नवीन भारतं कृत्रिम बुद्ध्याः माध्यमेन अवसरान् अन्विष्यति, विश्वं च आध्यात्मिकतायाः मार्गं दर्शयिष्यति। विकसित भारतस्य दृष्टिकोणं प्रतिपादयन् श्रीमोदी प्रोक्तवान् यत् विकसित भारतस्य अर्थः विकासेन सह एव उन्नतिः अपि अस्ति। नवकार महामंत्र का एक दर्शन विकसित भारत के विजन से जुड़ता है। मैंने लाल किले से कहा है, विकसित भारत यानी विकास भी विरासत भी, एक ऐसा भारत जो रुकेगा नहीं, जो थमेगा नहीं, जो ऊंचाई छुएगा लेकिन अपनी जड़ों से नहीं कटेगा। विकसित भारत अपनी संस्कृति पर गर्व करेगा, इसलिए हम अपने तीर्थंकरों की शिक्षाओं को सहेजते हैं। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री अमेरिकायाः आयातिते चीनेन अमेरिकातः आयातितेषु वस्तुषु 84% अतिरिक्तशुल्कः संस्थापितुं घोषणा कृता अस्ति। चीनस्य वित्तमन्त्रालयेन कथितम् अस्ति यत् नवीनशुल्कः अप्रैल मासस्य 10 दिनाङ्कात् मध्यरात्रितः प्रभावम् आनेष्यति। इतः पूर्वम् अमेरिकायाः राष्ट्रपतिना डोनाल्ड ट्रम्पेन चीनदेशात् आयातितेषु वस्तुषु 4% शुल्कः संस्थापितः आसीत्। अद्य प्रकाशिते एकस्मिन् श्वेतपत्रे चीनेन आरोपः प्रख्यापितः यत् व्हाइट हाउस इत्यनेन वैश्विक व्यापार व्यवस्थायाः, वैश्विक औद्योगिक आपूर्ति श्रृङ्खलानां सुरक्षायाः, स्थिरतायाः च गम्भीरहानिः कृता अस्ति। अस्मिन् मध्ये चीनः अकथयत् यत् बीजिंगः एतत् समाधातुं वाशिंगटनेन सह संवादं कर्तुम् इच्छति। अमेरिकायाः राष्ट्रपति डोनाल्ड ट्रम्पः चीनदेशात् आयातितेषु वस्तुषु 4% आयातशुल्कः संस्थापितवान्। नवीन आयात संरचना चीनद्वारा अमेरिकी आयातेषु वस्तुषु प्रख्यापितं 34% आयातशुल्कं प्रतिग्रहीतुं ट्रम्पस्य प्रत्युत्तररूपेण समुपागच्छत्। केन्द्रीय वित्तमन्त्रिणा निर्मला सीतारमणवर्यया उक्तं यत् वैदेशिक निवेशकेभ्यः प्रतिस्पर्धात्मक उन्नत्यवसराय अवसरदानार्थं तेषां प्रतिपुष्ट्यर्थं च भारतप्रशासनपक्षतः उत्थाप्यमानानां पदक्षेपाणां प्रशंसा कृता। लण्डननगरे आयोजिते भारत यूके इत्येतयोः निवेशकानां चक्रमञ्चीय सम्मेलने भाषमाणया सीतारामणेन सातत्यपूर्णा वृद्धिं स्थिरीकरणे नवभारतदेशस्य आकारदाने च बहुपक्षीय समर्थनस्यापि प्रशंसा कृता। निवेशाय निवेशकेभ्यश्च अनुकूल वातावरण सन्नद्धतायै प्रक्रियाणां प्राशासनिक परिष्काराणां च वर्धापनाय तया प्राशासनिक सत्प्रयासाः प्रशंसिताः। Over the last 2.5 decades, globalization has presented India with unprecedented opportunity in trade, in investment and also in technical advancement. As a trusted investment destination, India has attracted cumulative gross FDI, that is a foreign direct investment inflows, exceeding $1 trillion since 2000. Investor-friendly policies, a vibrant innovation ecosystem and improving global competitiveness continue to attract capital and technology into our country. अद्य नेपालस्थे काठमाण्डु नगरे बहुक्षेत्रीय प्रौद्योगिक्या सह आर्थिक सहयोगाधारितस्य बिम्स्टेक इत्याख्यस्य समूहस्य नेतृत्वे कृषिमन्त्रिणां तृतीयं सम्मेलनं समायोजितम्। अवसरेऽस्मिन् भाषमाणेन भारतीय कृषिमन्त्रिणा शिवराज सिंह चौहानेन जलवायु परिवर्तन, प्राकृतिक कृषि, आभासीय कृषि अभियानादृशु कृषिक्षेत्रीय विषयेषु भारतस्य दृष्टिकेति विषये प्रकाशः पातितः इति वार्ताः।